नमस्कारः। ईपीजी पाठशालायां भवतां समेषां स्वागतम्। ज्योतिषशास्त्राधारिते षोडशे पत्रे लघुपाराशरी इत्याख्ये ग्रन्थे द्वितीय अध्याये भवतां समेषां स्वागतम्। पाठेऽस्मिन् केन्द्राधिपत्यदोषः, राहुकेत्वोः विचारः, तदतिरिच्य केन्द्रत्रिकोणयोः सम्बन्धेन राजयोगविचारश्च अध्येष्यते भवता। केन्द्राधिपत्यदोषस्तु बलवान् गुरुशुक्रयोः इति ग्रन्थोक्तदिशा गुरुशुक्रयोः केन्द्राधिपत्यदोषः बलवत्तमः। पूर्वस्मिन् पाठे अस्माभिः अधीतं यत् शुभग्रहाः यदि केन्द्रेशाः भवन्ति चेत् अशुभत्वं भवति, अर्थात् ते शुभफलं न यच्छन्ति। शुभग्रहेष्वपि गुरुशुक्रयोः केन्द्राधिपत्यदोषः सर्वाधिकः भवति। तौ यदि केन्द्रेशौ भवतः तर्हि सर्वाधिकं दोषं जनयतः। तदतिरिच्य तयोः मारकेशत्वदोषमपि अत्यधिकं भवति। राहुकेतु वस्तुतः यस्मिन् भावे अथ च येन भावेशेन सह सम्बन्धं कुरुतः तद्वशादेव तदनुगुणमेव फलं कुरुतः। तदतिरिच्य केन्द्रत्रिकोणेशयोः सम्बन्धबलात् ग्रन्थेऽस्मिन् यः विशिष्टः योगः प्रतिपादितः तत्र यः सम्बन्धः सः चतुर्धा विज्ञेयः। अन्योन्यदृष्टिसम्बन्धः, अन्योन्याश्रितयोगसम्बन्धः, अन्यतरदृष्टिसम्बन्धः, सहवाससम्बन्धश्च। एतैः सम्बन्धैः सम्बन्धितयोः केन्द्रत्रिकोणेशयोः यदा कुण्डल्यां स्थितिर्भवति तर्हि तौ राजयोगं जनयतः। एतेषु विषयेषु अस्मिन् पाठे विशदतया अध्ययनं क्रियते अस्माभिः। तर्हि पाठमिमं पठामः। केन्द्राधिपत्यमारकत्वदोषौ। मारयतीति मारकः इति व्युत्पत्त्या यः आयुनाशं करोति सः मारकः। आयुषः विचारः अष्टमभावात् क्रियते। एवं यस्मात् भावात् तस्य आयुषः नाशः व्ययो वा विचार्यते स एव मारकभावः। विचार्यमाणभावात् द्वादशः भावः तस्य व्ययत्वेन स्वीक्रियते। यथा लग्नात् द्वादशः लग्नस्य शरीरस्य व्ययभावः। एवमेव अष्टमभावात् व्ययस्थानं भवति सप्तमभावः। तस्मादेव आयुषः व्ययः विचार्यते। अतः असौ सप्तमभावः एव मारक इति संज्ञया व्यवह्रियते। एतदतिरिच्य द्वितीयभावस्यापि मारक इति संज्ञा ज्ञेया। तस्य मारकस्य ग्रहवशात् प्राबल्यं कथम् एधते क्षीयते वा इति एतत् सर्वम् अत्र विचार्यते। अनेन सह केन्द्राधिपत्यदोषस्यापि तैक्ष्ण्यम् अत्र विस्तरेण विविच्यते। विषयेऽस्मिन् ग्रन्थकारः वक्ति यत् केन्द्राधिपत्यदोषस्तु बलवान् गुरुशुक्रयोः मारकत्वे च तयोर्मारकस्थानसंस्थितिः बुधस्तदनु चन्द्रोऽपि भवेत् तदनु तद्विधः इति। केन्द्राधिपत्यदोषस्तु शुभग्रहाणां केन्द्रस्य आधिपत्येन यः दोषः अशुभत्वं वा स तु गुरुशुक्रयोः बलवान्, अर्थात् अन्येषां शुभग्रहाणामपेक्षया एतयोः गुरुशुक्रयोः प्रबलः भवति। तयोः अर्थात् तथाविधकेन्द्रेशयोः गुरुशुक्रयोः मारकस्थानसंस्थितिः द्वितीयसप्तमभावयोः स्थितिः अथवा मारकत्वे द्वितीयसप्तमभावयोः आधिपत्ये सति च एवं उपर्युक्तस्थित्यामपि बलवान् भवति। तद्विधः शुभः शुभग्रहैः युक्तः केन्द्राधिपत्यदोषान्वितः मारकत्वदोषोपेतो वा बुधः तदनु अर्थात् दोषे तत्पश्चवर्ती अर्थात् पूर्वोक्तगुरुशुक्रयोः केन्द्राधिपत्यमारकेशत्वदोषापेक्षया अल्पदोषदः भवेत्। तद्विधः चन्द्रोऽपि पक्षबलयुक्तत्वात् शुभः केन्द्राधिपदोषसमन्वितः मारकत्वदोषयुतः वा चन्द्रमा तदनु भवेत् बुधापेक्षया अल्पदोषप्रदो भवेत्। अर्थात् केन्द्राधिपत्यदोषेण मारकदोषेण च सर्वाधिकग्रस्तौ गुरुशुक्रौ भवतः। तयोरपेक्षया बुधः अल्पतरदोषप्रदः एवं चन्द्रः सर्वाल्पदोषभाग् भवति। अतः यदि गुरुशुक्रौ केन्द्राधिपौ मारकौ वा भवतः तर्हि सर्वाधिकम् अशुभत्वं जनयतः। तदपेक्षया बुधः अल्पं दोषं जनयति। तथा चन्द्रः केन्द्रेशः मारकेशो वा भूत्वा गुरुशुक्रबुधानामपेक्षया सर्वाल्पं दोषम् उत्पादयति। वस्तुतः ग्रहेषु विशिष्टशुभौ गुरुशुक्रौ भवतः। अतः तावेव केन्द्राधिपत्यवशात् विशिष्टौ अशुभावपि ज्ञेयौ। यतो हि विशिष्टे निर्मले वस्तुनि मलिनता स्फुटतरेण दृश्यते। बुधस्तु कदाचित् पापग्रहसंयोगात् अशुभो भवति। अतः अस्मै केन्द्राधिपस्य दोषः अल्पतर एव। चन्द्रस्तु पक्षवशात् बली निर्बलो वा भवति। क्षीणे चन्द्रे सति केन्द्राधिपत्यदोषः अत्यल्प एव।
मारकदोषमपि केन्द्राधिपदोषवत् गुर्वादिषु क्रमेण अपचीयते। अतः गुरुशुक्रयोरपेक्षया बुधस्य मारकशक्तिरल्पतरा तथा बुधापेक्षया चन्द्रस्य मारकशक्तिः अल्पतमा विज्ञेया। सप्तमस्थानं मारकस्थानं केन्द्रस्थानं विषमसंख्यकभावम् अस्ति। त्रिकोणमपि विषमं वर्तते। अतः कोऽपि सप्तमेशः त्रिकोणेषु न भवितुमर्हति। गुरुः शुक्रः बुधः चन्द्रो वा मारकेषु भूत्वा केन्द्रेषु भवति तर्हि असौ शुभतां न प्राप्नोति। क्रूरग्रहाणां कृते मारकेशत्वदोषः नास्ति। गुरुबुधयोर्मध्ये यः कोऽपि एकस्य केन्द्रस्य स्वामी भवति तस्य अपरराशिः स्वयमेव द्वितीयकेन्द्रे तिष्ठति। स्थितिरियं द्विस्वभावलग्नेषु भवति। अतः एतयोः केन्द्राधिपदोषः सप्तमभावाधिपत्ववशादेव। यतो हि सप्तमस्थानं न केवलं केन्द्रस्थानम् अपितु मारकस्थानमपि वर्तते। अतः सप्तमेतरकेन्द्रस्याधिपौ सन्तौ उभावपि न अशुभदौ प्रत्युत शुभावेव, यत् ग्रन्थान्तरेषु पञ्चमहापुरुषयोगेन व्याचक्ष्यते। उदाहरणार्थं मेषलग्नस्य कुण्डल्यां सप्तमेशः शुक्रः द्वितीयेषोऽपि भूत्वा प्रबलमारकेषु भवति। मिथुनलग्नस्य कुण्डल्यां गुरुः सप्तमेषु भूत्वा दशमेशः तथा वृश्चिकलग्नस्य कुण्डल्यां शुक्रः सप्तमेशः सन् व्ययेषु वर्तते। धनुलग्नस्य कुण्डल्यां सप्तमेशः बुधः दशमेशः तथा कन्यालग्नस्य कुण्डल्यां गुरुः सप्तमेशः चतुर्थेशश्च विद्यते। एते सर्वेपि ग्रहाः तत्तत्कुण्डलीषु त्रिकोणेशाः न भवितुमर्हन्ति। अथ च कोऽपि क्रूरग्रहः सप्तमेशः सन् अन्यकेन्द्राधिपो न भवितुमर्हति। अतः क्रूरग्रहाय केन्द्राधिपदोषः न प्रवर्तते। यदा शुक्रः सप्तमेशः भवति तदा अयं द्वितीयेशः व्ययेषु वा भवितुमर्हति। शुक्रः मेषलग्ने द्वितीयसप्तमयोः तथा वृश्चिकलग्ने व्ययसप्तमयोः स्वामी भवति। एकत्र मेषलग्ने द्वितीयस्यापि मारकेशत्वेन ग्रहणात् शुक्रः अशुभतरः तथा अपरत्र वृश्चिकलग्ने स्थानान्तरानुगुण्येन इति नियमात् व्ययेशस्य शुक्रस्य सप्तमभावाधिपत्येनैव मारकेशत्वेनैव वा अशुभत्वं निश्चीयते। अत एव शुक्रस्यापि प्रबलकेन्द्राधिपत्यदोषे कारणं तस्य मारकेशत्वमेव, अर्थात् सप्तमेतरकेन्द्रस्य अधिपः सन् शुक्रः न तथा दोषप्रदः। अथ च केन्द्राधिपत्यदोषनिर्धारणात् प्राक् इदमपि अवधेयं यत् पूर्वप्रसङ्गेषु लग्नेशस्य तादृशं शुभत्वम् अस्माभिः प्रत्यक्षीकृतं यत् तेन सम्बन्धात् अष्टमेशस्यापि दोषः व्यपगच्छति। तर्हि एतादृशः लग्नेषु भूत्वा कथं कोऽपि ग्रहः क्रूरः सौम्यो वा अशुभत्वम् आप्नुयात्, अर्थात् लग्नेषु भूत्वा कोऽपि ग्रहः अशुभः न भवति। एवमपि वक्तुं शक्यते यत् लग्नेषु भूत्वा सौम्यग्रहः केन्द्राधिपत्यदोषी न भवति। मङ्गलस्य योगकारकत्वविचारः। पूर्वमुक्तं यत् पापग्रहे केन्द्रेशे सति तस्य अशुभफलं न लभ्यते, अपि तु दशमेशे सति सः शुभफलं यच्छति। किन्तु अत्र भौमस्य विषये विशिष्य उक्तं वर्तते यत् केवलं दशमेशो भूत्वा सः शुभः न भवितुं शक्नोति, अपि तु भौमः तदैव शुभो भवेत् यदा असौ केन्द्रेशेन सह त्रिकोणेशोऽपि भवेत्। तथा हि वक्ति ग्रन्थकारः। कुजस्य कर्मनेतृत्वप्रयुक्ता शुभकारिता त्रिकोणस्यापि नेतृत्वे न कर्मेशत्वमात्रतः इति। अर्थात् कुजस्य अर्थात् मंगलस्य आधिपत्ये प्रयुक्ता या शुभकारिता शुभता सा कर्मेशत्वमात्रतः अर्थात् केवलं दशमभावस्य ईशत्वेन आधिपत्येन न भवति, अपि तु त्रिकोणभावस्य नेतृत्वे आधिपत्ये अपि ज्ञेयः। अर्थात् मंगलः यदा केवलं दशमेशः भवति तदा शुभफलं न यच्छति, अपि तु यदा असौ दशमभावेन सह त्रिकोणभावस्यापि स्वामी भवति तदा एव शुभफलप्रदो भवति। अतः भौमः एकत्र लग्न चतुर्थ सप्तमेति केन्द्रत्रयस्य स्वामी भूत्वा अशुभफलं न यच्छति, अपरत्र केवलं दशमेशो भूत्वा न शुभं प्रयच्छति इति श्लोकोक्ता स्थितिः कर्कलग्न एव भवति। यस्मिन् मंगलः पंचमभावस्य दशमभावस्य च स्वामी भवति। अत्र केन्द्रस्थानस्य दशमभावस्य अधिपो भूत्वा असौ त्रिकोणस्थानस्य पंचमस्य ईशोऽपि भवति। अतः अत्र मंगलः योगकारकः शुभश्च। इत्थं कुजे यत् शुभकारित्वम् उक्तं तत् तस्य त्रिकोणाधिपत्येन न तु तस्य केन्द्राधिपत्येन। यतो हि केन्द्रेषु भूत्वा तस्य केवलं स्वाभाविकं पापत्वं नश्यति, न तु शुभस्य आधानं भवति। तस्मिन् शुभता तु केवलं त्रिकोणस्य आधिपत्येनैव सम्भवति।
अनेन इदमपि सिद्ध्यति यत् पापग्रहः केन्द्राधिपतिर्भूत्वा यदि त्रिषडायाधिपो भवेत् तर्हि तु पापी एव स्यात्। यथा कुम्भलग्ने मङ्गलः केन्द्रेण दशमभावेन सह त्रिषडायान्तर्गतेषु अन्यतमस्य तृतीयभावस्य अपि अधिपो भवति। अतः अत्र मङ्गलः अशुभः एव अवगन्तव्यः इति राहुकेतुविचारः। एतावता सूर्यादिग्रहाणां विविधभावेषु स्थितिवशात् शुभाशुभत्वम् उक्तम्। सम्प्रति अवशिष्टयोः छायाग्रहयोः राहुकेत्वोः शुभाशुभत्वं विचार्यते। अत्र मनसि शङ्का जागर्ति यत् सूर्यादिग्रहाणां तु एकस्मिन् द्वयोर्वा राश्योः आधिपत्यं भवति, तथा तत्तद्राशीनां भावविशेषे स्थितिवशात् ते सूर्यादयः शुभाः अशुभाः वा कथ्यन्ते। किन्तु राहुकेतु तु छायाग्रहौ वर्तेते, अर्थात् तयोः राश्यभावः। राश्यभावात् कुत्र अर्थात् कस्मिन् भावे तौ शुभौ अशुभौ वा इत्यस्य निर्णयः कथं कर्तव्यः तदत्र ग्रन्थकारः निर्दिशति। यद्यद्भावगतौ वापि यद्यद्भावेश संयुतौ तत्तत्फलानि प्रबलौ प्रदिशेतां तमोग्रहौ इति। तमोग्रहौ राहुकेतु यद्यद्भावगतौ यस्मिन् यस्मिन् भावे स्थितौ स्यातां वा अथवा यद्यद्भावेश संयुतौ यद्यद्भावस्य अधिपतिना ग्रहेण युतिं कुर्यातां तत्तत्फलानि तत्तद्ग्रहस्य शुभम अशुभम वा फलं प्रबलौ आधिक्येन प्रदिशेतां प्रकटयेतां। राहुकेतुश्च यस्मिन् भावे तिष्ठेताम् अथवा यद्भावाधिपतिना सह उपविशेतां तत्तद्भावस्य तत्तद्भावाधिपतिनः वा यानि फलानि तानि अधिकतया प्राप्यन्ते। वस्तुतः राहुकेतु छायाग्रहौ तमोग्रहौ वा वर्तेते। चन्द्रस्य भ्रमणमार्गः अर्थात् विमण्डलं सूर्यस्य पृथिव्याः वा भ्रमणमार्गं द्वयोः बिन्दुवोः भिनत्ति। तौ द्वौ छेदनबिन्दु सम्पादबिन्दु वा राहुकेतु इति संज्ञया अभिधीयेते। तत्र यस्मात् बिन्दोः चन्द्रः स्वविमण्डले उत्तरदिशि गच्छति तद् राहुः इति, एवं यस्मात् बिन्दोः चन्द्रः दक्षिणदिशि याति तत् केतुः इत्युच्यते। एतयोः द्वयोः बिन्दुवोः यदा चन्द्रः आगच्छति तदा पृथिव्यां तमः उत्पद्यते, अतः एतौ तमोग्रहौ कथ्येते। तयोः स्थितिः भूच्छायायाः पतनादेव सम्भाव्यते, अतः एतयोः छायाग्रहौ इत्यपि संज्ञा अस्ति। यथा छाया पिण्डरूपा न भवति तथैव राहुकेतु अपि पिण्डौ न भवतः तयोः छायारूपत्वात्। किञ्च सूर्यस्य पृथिव्याः वा प्रतिक्षणं चलनात् तच्छायायाः राहुकेतुरूपात्मिकायाः राशिचक्रे स्थितिः परिवर्तमाना भवति। कथनस्य अयमाशयः यत् छायारूपौ एतौ राहुकेतु चलौ गतिमन्तौ स्तः। अतः यद्यपि अपिण्डत्वात् तयोः किमपि गृहं राशिर्वा न निर्धारितः तथापि प्रतिराशौ तयोः गमनं तु भवत्येव। स्वराश्यभावात् तयोः पृथक्तया फलं नोक्तम्, अपितु यद्यद्भावगतौ इति पदेन ययोः राश्योः भावयोर्वा एतौ भवतः तत्तद्राशेः भावस्य वा स्वामिग्रहवशाद् एव एतौ फलं कुरुत इति ग्रन्थकारस्य मतम्। किन्तु बहवः ज्योतिर्विदः मतमिदं नाङ्गीकुर्वन्ति, व्यवहारेऽपि न तथा दृश्यते। यतो हि सूर्यस्य चन्द्रस्य वा राशौ स्थित्वा एतौ सूर्यवत् चन्द्रवद्वा फलं न कुरुतः, अपितु पापग्रहवत् तद्विपरीतं तद्भावनाशरूपं फलं प्रयच्छतः। अथ च एकत्र एतौ तृतीय षष्ठ द्वादश भावेषु विशिष्टं शुभफलं कुरुतः, अपरत्र पंचम सप्तम भावयोः स्थित्वा क्रमशः अपत्यसुखस्य तथा कलत्रसुखस्य नाशं कुरुतः। अनेन यद्यद्भावगतौ इति ग्रन्थकारवचनं राहुकेत्वोर्विषये पूर्णतया न संघटते। किञ्च यद्यद्भावगतौ इत्यनेन किं ग्रहाधिष्ठितयोः द्वयोः भावयोः फलं राहुः केतुः वा करोति, अथवा तयोः यस्मिन् भावे राहुः केतोर्वा स्थितिः केवलं तस्यैव भावस्य फलं करोति इति प्रायः सर्वेपि ज्योतिर्विदः वदन्ति यत् राहुः केतुर्वा केवलं तस्यैव भावस्य फलं प्रभावयति यस्मिन् तिष्ठति, न तु तद्ग्रहाधिष्ठितस्य इतरभावस्य। उदाहरणार्थं यदि तुलालग्नस्य कुण्डल्यां राहुः नवमे भावे मिथुनराशौ तिष्ठति तर्हि केवलं नवमभावस्यैव फलं प्रभावयति। नवमेशस्य बुधस्य अपरेण कन्याराशियुतेन द्वादशेन भावेन नवमस्थराहोः सम्बन्धः न भवति। यथा छाया विविधाधारेषु पतन्ति तदाधारवद् भूत्वापि आत्मरूपं न त्यजति, तथैव राहुकेतु विविधभावेषु स्थितिवशात् तत्तद्भावानुरूपौ भूत्वापि निजप्रकृतिं न त्यजतः। कस्मिंश्चित् भावे राहुकेतुर्वा एकाकी भवतु केनचित् ग्रहेण सह मिलित्वा वा निजस्वभावतारतम्येनैव तद्भावानुगुणं फलं करोति।
अतएव एकाकी सन् अयं राहुः केतुर्वा त्रिकोणे शुभः, अष्टमे शुभः, केन्द्रे समः, द्वितीय सप्तमयोः मारकेशः, द्वादशे समः किन्तु व्ययकारकः भवति। अतः राहुः केतुर्वा भावभावेश सम्बन्धानुगुणमेव फलं करोति इति कथनादेव न सर्वं सेत्स्यति। यतो हि तयोः स्वतन्त्रप्रभावोऽपि अस्ति यत् तत्तद्दशान्तरदशायाम् अनुभूयत एव। अनेनैव हेतुना बहुषु ज्योतिषग्रन्थेषु तयोः गृह उच्च मूलत्रिकोणादिराशयः अपि निर्दिष्टाः वर्तन्ते। अतः निष्कर्षरूपेण इदं वक्तुं शक्यते यत् प्रबलौ भूत्वापि राहुकेतु न स्वत्तु स्वतन्त्रतया तद्भावस्य शुभम् अशुभं वा फलं कुरुतः, न तु पूर्णतया तद्भावभावेशानुगुणमेव फलं कुरुतः, अपि तु तौ शुभाशुभभावेशस्य ग्रहस्य फले निजप्रभावोत्पादनपुरस्सरं साहाय्यं कुरुतः। राजयोगस्वरूपम्। प्रथमाध्याये इदमधीतं यत् सर्वेपि त्रिकोणाधिपतयः शुभफलप्रदाः भवन्ति। तथा इदमपि ज्ञातं यत् त्रिकोणाधिपापेक्षया केन्द्राधिपतयः बलिनः भवन्ति। अत्र केन्द्रत्रिकोणाधिपसम्बन्धेन विशिष्टयोगाः राजयोगाः वा उच्यन्ते, ये विशेषफलदायकाः भवन्ति। तर्हि कथमेते योगाः इत्यत्र निरूप्यते। केन्द्रत्रिकोणपतयः सम्बन्धेन परस्परम् इतरैरप्रसक्ताश्चेत् विशेषफलदायकाः इति। केन्द्रत्रिकोणपतयः केन्द्रस्थानस्य लग्न चतुर्थ सप्तम दशम भावेष्वन्यतमस्य पतयः ग्रहाः, त्रिकोणस्थानस्य लग्न पंचम नवम भावेष्वन्यतमस्य पतयः ग्रहाश्च परस्परं संबंधेन चतुर्विधसंबंधेन युक्ताश्चेत् यदि इतरैः केन्द्रत्रिकोणमतिरिच्य अन्यैः त्रिषडायादिभावैः तद्भावस्वामिभिः ग्रहैर्वा अप्रसक्ताः अयुक्ताः असंबद्धाः भवेयुः, तर्हि विशेषफलदायकाः विशिष्टरूपेण शुभप्रदाः योगकारकाः भवन्ति। वस्तुतः कोऽपि ग्रहः केन्द्रेषु भूत्वा विस्मृतप्रकृतिर्भवति। अस्यां स्थितौ असौ यादृशेन ग्रहेण सम्बन्धं करोति तत्स्वभाववशात् शुभाशुभफलप्रदो भवति। तथा हि उच्यते विस्मरन्ति स्वभावं स्वं जाया राज्यसुखाधिपाः शुभसम्बन्धतस्तेषां शुभत्वमुचितं स्मृतम् इति। अतः केन्द्रेशः यदि केवलं त्रिकोणेशेन पंचमेशेन नवमेशेन वा सम्बन्धं स्थापयेत् तर्हि नूनमेव विशिष्टशुभदः राज्य अधिकार उच्चपद सम्मानप्रदो भवेत्। अत्र मनसि प्रश्न उदीयेत् यत् शुभग्रहाणां गुरुवादीनां केन्द्राधिपत्यदोषः उक्तः, तर्हि तद्दोषान्विते सति किं ते त्रिकोणेशेन सह सम्बन्धं विधाय राजयोगप्रदाः भवन्ति वा न वा? उत्तरमस्ति यत् अवश्यमेव। यतो हि योगोऽयं केन्द्रत्रिकोणभावसम्बन्धवशाद् उत्पद्यते। अतः अस्मिन् केन्द्रत्रिकोणभावयोः प्राधान्यं वर्तते, न तु तद्भावेशस्य। अस्माद्धेतोः शुभग्रहाः अपि केन्द्रेशाः सन्तः त्रिकोणेशेन सह सम्बन्धं संस्थाप्य योगममुं जनयितुम् अर्हाः यदि ते त्रिकोणातिरिक्तभावेशेन सह सम्बन्धं न कुर्युः। त्रिकोणातिरिक्तभावेशेन सह सम्बन्धं कृत्वा केन्द्रेशः त्रिकोणेशो वा यदि मिथः सम्बन्धिनौ भवतः तर्हि तौ राजयोगं तु जनयतः, किन्तु अयं योगः न तथा विशिष्टफलप्रदः, प्रत्युत सामान्यफलप्रदः। वस्तुतः श्लोके इतरैरप्रसक्ताश्चेत् इति पदमिदं तादृशानां केन्द्रेशत्रिकोणेशानां कृते प्रयुक्तोऽस्ति येषाम् अपरराशिरपि केन्द्रत्रिकोणयोरन्यतमेषु भावेषु स्यात्, न तु त्रिषडादिषु। इतरैरप्रसक्ताः एते निर्दुष्टाः ग्रहाः एव सम्पूर्णं योगस्य फलं यच्छन्ति, अन्यथा त्रिषडायादिभिः तत्स्वामिभिर्वा प्रसक्ताः सम्बद्धाः पूर्णफलं तु न ददति। प्रत्युत इतरेषाणां मारकेशाद्यशुभग्रहाणां दशादिषु अशुभफलमपि लभते जातकः। उदाहरणार्थम् एका कुण्डली उपस्थाप्यते। इयं कुम्भलग्नस्य कुण्डली वर्तते। अत्र शुक्रः केन्द्रत्रिकोणयोः चतुर्थनवमभावयोः स्वामी भूत्वा योगकारको वर्तते। अयं शुक्रः विशिष्टं राजयोगं निर्माति। अस्मिन् शुक्रः केन्द्रेशत्वेन चतुर्थभावाधिपत्येन पंचमेशं त्रिकोणेशं बुधं युनक्ति सहवाससम्बन्धं करोति। इत्थं शुक्रः स्वदशायां पूर्णफलदो भविष्यति। किन्तु यतो ह्यत्र शुक्रस्य रन्ध्रेश आयेषाभ्यां बुधगुरुभ्यामपि युतिसम्बन्धो वर्तते, अतः श्लोकोक्तनियमानुसारेण इतरप्रसक्तिवशात् योगोऽयं न उत्कृष्टतमः। तेन योगस्यास्य सम्पूर्णफलं न प्राप्नोति जातकः। किञ्च रन्ध्रायेषयोरन्यतरस्य अन्तरप्रत्यन्तरदशायां जातकेन योगस्यास्य पाके स्वास्थ्य आयसम्बन्धिचिन्तया ह्रासोऽपि अनुभूयते।
एतद्विहाय अपरोपि योगः अन्यतरदृष्टिसम्बन्धजन्यः अत्र कुण्डल्यां दृश्यते, यस्मिन् लग्नभावाधिपत्येन त्रिकोणेशः शनिः केन्द्रेशं सप्तमाधिपं स्वमकरराशिगतसूर्यं पश्यति। यद्यपि रविशनि मिथः शत्रु वर्तेते, तथापि अत्र तयोः केन्द्राधिपत्यात् विशिष्टयोगजफलं लभ्यते। किन्तु अत्रापि पूर्णयोगजफलं न भुनक्ति जातकः, यतो हि त्रिकोणेशः शनिः इतरेण व्ययभावेन स्वामित्वात् प्रसक्तोऽस्ति। अतः स्वशत्रुगृहे स्थिते शत्रुणा दृष्टे सत्यपि सूर्ये जातकः सूर्यदशायां सामान्यतया स्त्रीविषयकं शुभफलम् आप्नोति। योगकारकसम्बन्धस्य प्रकाराः। पूर्वोक्तोदाहरणे सहवाससम्बन्धस्य अन्यतरदृष्टिसम्बन्धस्य च उल्लेखः कृतः। अनेन शङ्केयं जायते यत् केन्द्रत्रिकोणयोर्मध्ये योगार्थं सम्बन्धः कतिविधो भवितुमर्हति। तत् श्लोकमाध्यमेन समाधत्ते यत् व्यत्ययाश्रयसम्बन्धश्चान्योन्यालोकसम्भवः एकस्य राशौ संस्थित्य तदीशालोकनादपि सहवासाश्च सम्बन्धा इत्येतेषुश्चतुर्विधाः अत्रापि पूर्वपूर्वाः स्युः सम्बन्धाः बलवत्तराः इति। श्लोकेऽस्मिन् चतुर्धा सम्बन्धः प्रकटितः। व्यत्याश्रयसम्बन्धः अन्योन्यस्य राशौ स्थितिवशात्, अन्योन्यालोकसम्भवः अर्थात् पारस्परिकदृष्टिजन्यः, एकस्य राशौ संस्थित्य तदीशालोकनात् अर्थात् एकस्य राशौ स्थित्वा तद्राशिस्वामिना दृष्टिवशात् अर्थात् अन्यतरदृष्टिसम्बन्धः। एवं चतुर्थः सहवाससम्बन्धः अर्थात् युतिसम्बन्धः। अत्रापि पूर्वपूर्वाः सम्बन्धाः बलवत्तराः स्युः। एते पूर्वपूर्वक्रमेण बलवत्तराः अर्थात् एतेषु प्रथमः सम्बन्धः बलवत्तमः, अत्रापि पूर्वपूर्वाः सम्बन्धाः बलवत्तराः स्युः अर्थात् एते पूर्वपूर्वक्रमेण बलिनः। नाम एतेषु प्रथमः सम्बन्धः बलवत्तमः, तस्मात् द्वितीयः अल्पबली, तदनु तृतीयः, ततश्चतुर्थः सहवाससंज्ञकः सर्वाल्पबली अवगन्तव्यः। केन्द्रत्रिकोणेशयोः कस्यां स्थितौ एते सम्बन्धाः सम्भवन्ति इत्यत्र बिन्दुशः विविच्यते। योगस्यास्य सम्भावनाय सर्वप्रथमं तु इदम् आवश्यकं यत् योगकारकौ ग्रहौ द्वयोर्द्वयोः भावयोः राश्योः स्वामिनौ भवेताम्, यत्र एकः भावः त्रिकोणे अपरश्च केन्द्रे स्यात्। किन्तु कस्यामपि कुण्डल्यां योगकारकौ द्वावपि ग्रहौ उभयोः केन्द्रत्रिकोणभावयोः स्वामिनौ न भवतः। अतः तयोः ग्रहयोर्मध्ये कस्यचित् एकस्य एकैकः भावः केन्द्रे त्रिकोणे च स्यात्, एवं अपरस्य एकः भावः केन्द्रे त्रिकोणे वा स्यात्। यथा वृषलग्ने शनिः केन्द्रत्रिकोणयोः नवम-दशमभावयोः अधिपः सन् यदि पञ्चमेशेन बुधेन सम्बन्धं कुर्यात् तर्हि विशिष्टयोगं जनयति। अथवा उभयोः योगकारकयोः ग्रहयोः एकैकः राशिः केन्द्रे त्रिकोणे वा स्यात्। यथा मेषलग्ने केन्द्रस्य सप्तमभावस्य अधिपतिः शुक्रः त्रिकोणेशेन नवमाधीशेन गुरुणा सह सम्बन्धं स्थापयति। यद्यपि रविचन्द्रयोः केवलम् एकैकस्मिन् भावे एव स्वामित्वं भवति, किन्तु अनेन इदं न विभाव्यं यत् एतौ योगकारकौ न भवितुमर्हतः। वस्तुतः कुण्डल्याः केवलं मिथुनकन्येति लग्नद्वयं हित्वा अवशिष्टेषु 10 लग्नेषु कदाचित् रविचन्द्रौ उभावपि, क्वचिच्च केवलं रविः चन्द्रो वा केन्द्रस्य अथवा त्रिकोणस्य अधिपो भवति। तत्रापि मृगेशवृश्चिकयोस्तु उभावपि रविचन्द्रौ केन्द्रत्रिकोणयोः स्वामिनौ भवतः। अतः अस्यां स्थितौ तु व्यत्याश्रयसम्बन्धात् सहवाससम्बन्धाद्वा एतौ मिथः योगकारकौ भवितुं शक्नुतः। अवशिष्टेषु वृष कर्क सिंह तुला धनु मकर कुंभ मीनेति 6 लग्नेषु रविचन्द्रयोः अन्यतरः केन्द्रेशः त्रिकोणेषु वा भवति। अस्यां स्थितौ अन्येन ग्रहेण केन्द्र त्रिकोण भावाधिपेन सह एतयोः अन्यतरः सम्बन्धचतुष्टयात् योगकारको भवितुमर्हति। योगस्यास्य वृष कर्क सिंह तुला मकर कुंभ लग्नेषु संभावना प्रायिकता वा अन्य लग्नापेक्षया अधिका भवति। यतोहि एतेषु लग्नेषु क्रमशः शनिः मंगलः, मंगलः शनिः शुक्रः, शुक्रः केन्द्रत्रिकोणयोराधिपत्यात् योगकारको भवति। तथा हि ग्रन्थकारेणाप्युक्तं केन्द्रत्रिकोणाधिपत्योः एकत्वे योगकारकौ अन्यत्रिकोणपतिना सम्बन्धो यदि किं परं। कोऽपि ग्रहः यदि उभयोः केन्द्रत्रिकोणभावयोः अधिपो भवति तर्हि सः योगकारक इति ज्ञेयः। अस्यां स्थितौ यदि अयम् अन्यत्रिकोणेशेन केन्द्रेशेन वा सम्बन्धं कुर्यात् तर्हि तस्मात् परम् उत्तमं किं स्यात्, अर्थात् तादृशः योगः सर्वोत्तमः भवेत्। अतः एतेषां सन्न्यादीनां वृषादिलग्नेषु अन्यग्रहेण सम्बन्धात् विशिष्टयोगनिर्माणस्य सम्भावना अन्यलग्नापेक्षया अधिका भवेत्। द्विस्वभावलग्नेषु अस्य योगस्य सम्भावना प्रायिकता वा अत्यल्पा भवति, यतो हि तेषु बुधगुरु द्वयोः केन्द्रयोः स्वामिनौ भवतः।
अनेन एतौ द्वौ मिथः सम्बन्धं संस्थाप्य योगकारकौ न भवितुमर्हतः। किञ्च रविचन्द्रौ मिथुनकन्यालग्नयोस्तु केन्द्रत्रिकोणेशौ न भवतः, तथा धनुलग्ने सूर्यः एवं मीनलग्ने चन्द्रः त्रिकोणेशः भवतः। ग्रन्थकारेण नवम दशम भावेशयोः योगकारकसम्बन्धं प्रकटयता पुनरेवमभाषि यत् निवसेतां व्यत्ययेन तावुभौ धर्मकर्मणोः एकत्रान्यतरो वापि वसेच्चेत् योगकारकौ। अर्थात धर्मकर्म भावयोः स्वामी सदोषौ निर्दोषौ वा यदि अन्योन्यस्य राशौ भवेताम्, अर्थात नवमेशः दशमेशस्य स्थाने एवं दशमेशः नवमेशस्य स्थाने स्यात्, उभावपि एकस्मिन्नेव स्थाने भवेताम्, उभयोः प्रथमः द्वितीयस्य स्थाने स्यात् एवं द्वितीयः अन्यस्थाने उपविश्य प्रथमं पश्येत्, अर्थात नवमेशः दशमेशस्य स्थाने एवं दशमेशः अन्यत्र स्थित्वा नवमेशं पश्येत् अथवा तद्विपरीतं स्यात्, तर्हि राजयोगोऽयम् उत्पद्यते। केन्द्रत्रिकोणेशयोः इतरैः अप्रसक्तिः अन्योन्यसम्बन्धश्च तदा एव जातु सम्भावी यदा एतौ केन्द्रत्रिकोणेशयोः इतरैरप्रसक्तिः अन्योन्यसम्बन्धश्च तदा एव जातु सम्भावी यदा एतौ केन्द्रत्रिकोणयोः एव स्यातां न तु अन्यत्र। यथा कर्कलग्नस्य कुण्डल्यां यदि दशमेशः मङ्गलः नवमे एवं नवमेशः गुरुः दशमे तिष्ठेत् तर्हि अयं व्यत्ययेन अन्योन्याश्रितयोगोऽस्ति। अत्र मङ्गलस्य द्वितीयो राशिः वृश्चिकः पञ्चमे एवं बृहस्पतेः अपरो राशिः धनुः षष्ठे विद्यते, किन्तु अत्र अन्योन्याश्रितयोगः पञ्चमषष्ठभावाधिपत्येन न अपि तु नवम-दशम-भावयोराधिपत्येन ज्ञेयः। किन्तु यदि नवम-दशमेशौ एकत्रैव भवतः तर्हि अयं द्वितीयश्रेण्याः योगो भवेत्। मेषराशिस्थैकत्रयोगात् वृश्चिकराशिगतैकत्रयोगः भिन्नफलं यच्छति। यद्यपि अन्योन्याश्रितयोगात् एकत्रयोगः अवरश्रेण्याः भवति, किन्तु यदि सम्बन्धकारकयोः अन्यतरः योगकारकः स्यात्, यथा अत्र मङ्गलः अस्ति, तर्हि एकत्रयोगः अन्योन्याश्रितयोगात् अधिकबली विज्ञेयः। अत्र इदमप्यवधेयं यत् योगकारकयोर्मध्ये यः इतरस्य राशौ यस्मिन् कस्मिन्नपि भावे तिष्ठेत् तद्राशीशवशादेव स्थितग्रहस्य शुभाशुभत्वमबोध्यं न तु तद्भाववशात्। यथा कर्कलग्नस्य कुण्डल्यां यदि दशमेशः मङ्गलः नवमेशस्य गुरोः धनुराशौ षष्ठे भावे स्यात् तर्हि षष्ठभावस्य दुस्थानेषु परिगणितत्वात् तत्रस्थ मङ्गलः अशुभप्रदो न भवति, अपि तु तद्राशिनाथस्य षष्ठेशस्य त्रिकोणाधिपत्यात् शुभप्रद एव भवति। विषयसङ्ग्रहः। इत्थम् अस्माभिः पाठेऽस्मिन् ये विषयाः अधीताः तेषु आदौ गुरुशुक्रयोः केन्द्राधिपत्यदोषः। यथा पूर्वमभिहितं यत् शुभग्रहाणाम् अशुभत्वं भवति यदि ते केन्द्रेशाः भवन्ति। तत्र विशिष्टम् अशुभत्वं द्वयोः गुरुशुक्रयोः भवति। न केवलं तयोः केन्द्राधिपत्यदोषः प्रबलतमः, अपि तु मारकत्वदोषः अपि प्रबलतमः भवति। तदनन्तरम् अस्माभिः मङ्गलस्य योगकारकत्वविषये ज्ञानं लब्धं यत् मङ्गलस्य शुभत्वं तस्य दशमेशत्ववशात् न प्रत्युत त्रिकोणेशत्ववशात् वर्तते। यथा कर्कलग्नस्य कुण्डल्यां मङ्गलः दशमभावस्य अधिपतिस्तु वर्तते, किन्तु असौ पञ्चमभावस्यापि अधिपतिः अस्ति। अतः अस्य शुभत्वं दशमेशत्वात् न प्रत्युत पञ्चमेशत्वात् वर्तते। एतदतिरिच्य अस्माभिः राहुकेतोः विषये अध्ययनं कृतं यत् राहुकेतु यस्मिन् भावे तिष्ठतः अथवा येन भावेशेन सह सम्बन्धं कुरुतः तस्य भावस्य अथवा तस्य भावेशस्य वा यथा फलं भवति तदनुगुणमेव तारतम्येन फलं यच्छतः। तदतिरिच्य अस्माभिः राजयोगविषयेपि अध्ययनं कृतं यत् केन्द्रेश-त्रिकोणेशयोः सम्बन्धवशात् राजयोगोऽयम् उत्पद्यते। अत्र सम्बन्धः चतुर्विधः: अन्योन्याश्रितयोगसम्बन्धः, सहसम्बन्धः, अन्योन्यदृष्टिसम्बन्धः, अन्यतरदृष्टिसम्बन्धः। एतैः सम्बन्धैः सम्बन्धितौ केन्द्रत्रिकोणेशौ यदि इतरैः अप्रसक्तौ भवेतां, नाम पापग्रहैः सह अथवा पापभावैः सह तयोः सम्बन्धः न स्यात्, तर्हि एतौ विशिष्टफलदौ भवेताम्। एतदतिरिच्य अस्माभिः योगकारकस्य विषयेपि ज्ञानम् अर्जितं यत् यः ग्रहः केन्द्रस्य एवं त्रिकोणभावस्य उभयोः भावयोः स्वामी भवति असौ योगकारकः विज्ञेयः। यदि एतादृशः योगकारकः ग्रहः अन्येन केन्द्रेशेन अथवा त्रिकोणेशेन सम्बन्धं कुर्यात् तर्हि योऽयं विशिष्टयोगः सः
अत्यधिकं फलं प्रयच्छेत् इति शम्। धन्यवादः।